मीना कुमारी नाम्यः पशुनेटगोत्रात् भवस्य एनं श्रीनिवास नामधेयस्य मंजुला नाम्यः यजाजुगोत्रात् भवस्य मेकलमल्लेश नामधेयस्य पशुनेटगोत्रात् भवस्य उदयकुमार नामधेयस्य पशुनेटगोत्रात् भवस्य नरेन्द्र नामधेयस्य पुरीवालगोत्रात् भवस्य श्रीनिवास नामधेयस्य वरिष्ठगोत्रात् भवस्य अक्षय नामधेयस्य नदिशट्लगोत्रात् भवस्य रामेश्वरं सत्यनारायण नाम्यः मार्कण्डेयगोत्रात् भवस्य नागभूषणं नामधेयस्य पशुनेटगोत्रात् भवस्य पुनपर्तिवेणुगोपाल नामधेयस्य श्रीलता नाम्यः वैनवलगोत्रात् भवस्य मल्लारेड्डी नामधेयस्य ज्योति नाम्यः कलिभागगोत्रात् भवस्य श्यामलादेवी नाम्यः रावोरी सरला नाम्यः मधुकर नामधेयस्य मधुसूदन नाम्यः शिवगोत्रात् भवस्य साईराम नाम्यः नागुलगोत्रात् भवस्य रमेश बाबू नाम्यः कौंडिन्यगोत्रात् भवस्य वसुप्रभु नामधेयस्य पशुनेटगोत्रात् भवस्य श्रवन्ती नाम्यः दिनेश कुमार नाम्यः देवकोण्डगोत्रात् भवस्य विनय कुमार पुष्पा नाम्यः कोकोण्डगोत्रात् भवस्य विजयलक्ष्मी पुष्पा नाम्यः सह कुटुम्बानाम् सौभाग्यमस्मै चित्राय दास्यं व्यपरेतना एवं वस्त्राणवे वसावसाधे जगोरक्षद्रावन्तवो हदर्गाः अवादजगमोदानविश्वर्तेन मित्रावरुणादजेधे हिरण्यरोपस्व हिरण्यचन्द्रगपान्नपात्सेद हिरण्यवर्णः हिरण्ययात् परिजाने निषद्या हिरण्यजातदद्यन्नमस् पुष्पावते प्रसोपते फलमेरफलाहुता अश्वा इव हत्परेर्वेरधः पार इष्णवः समस्ता पुष्पाणि समर्पयामि या फलनीर्या अफला पुष्पायाष्टपुष्पनेः बृहस्पतिप्रदोदास्तानो पञ्चस्वगोहदः गोपां पुष्पं वेद